पुरुषात्परम् एवं ध्यायति यो नित्यं योगी योगिनां परः नमो प्रातपतये नमो गणपते नमः प्रमदपते नमस्ते लम्बोदराय गदन्ताय विघ्नविनाशिने भोजकाय श्रीवरदमूर्तये नमो नमः भद्रं दधातु ॐ शान्तिश्शान्तिश्शान्तिः ॐ लं नमस्ते गणपतये त्वमेव प्रत्यक्षं तत्त्वमसि त्वमेव केवलं कर्तासि त्वमेव केवलं धर्तासि त्वमेव केवलं हर्तासि त्वमेव सर्वं कविदं ब्रह्मासि त्वं साक्षादात्मा नित्यं सुतं वस्मि सत्यं वस्मि अवद्भं माम् अववक्तारम् अवश्रोतारम् अवदातारम् अवधातारम् अवानुचानमोदिष्यम् अवपुरस्तादु अवदक्षिणात्तादु अवपश्चात्तादु अवोत्तरात्तादु अवचोद्भात्तादु अवाधरात्तादु सर्वतोमां पाहि पाहि संतादु ब्रह्माण्मयस्त्वं चिन्मयः त्वमानन्दमयस्त्वं ब्रह्ममयः त्वं सच्चिदानन्दादियोऽसि त्वं प्रत्यक्षं ब्रह्मासि त्वं ज्ञानमयो विज्ञानमयोऽसि सर्वं जगदन्वतो जायते सर्वं जगदन्वतो स्थितिः सर्वं जगदन्वैर्यमेष्टि सर्वं जगदन्वै प्रत्येति त्वं भूमिरापो नलोन्योर्वः त्वं जित्वारिवा परिमितावदानि त्वं गुणत्रयातीतः त्वं देहत्रयातीतः त्वं कालत्रयातीतः त्वं मूलाधारेषु नित्यं त्वं शक्तित्रयात्मकः वां योगिनो ध्यायन्ति नित्यं त्वं ब्रह्मा त्वं विष्णुस्त्वं रुद्रस्त्वमिन्द्रस्त्वमग्निस्त्वं वायुस्त्वं सूर्यस्त्वं चन्द्रमास्त्वं ब्रह्मभूर्भुवस्तु वरुं गणादीन् पूर्वमुच्चार्य वर्णादीन् तदनन्तरम् अनुस्वारः परतरः अर्धेन्द्रसितं भारिनिरुद्धं जगत्वमनुस्वरूपम् अकारपूर्वरूपम् अकारमध्यमरूपम् अनुस्वारश्चान्तिरूपम् बिन्दरुत्तररूपम् अनुसन्धानं संविदा सन्धिः